आम्नायाम्बुधिमादरेण, आम्नायाम्बुधिमादरेण सुमनः सङ्गा समुद्यन्मनो, सुमनः सङ्गा समुद्यन्मनो मन्धानं दृढभक्ति रज्जुसहितं, मन्धानं दृढभक्तिरज्जुसहितं कृत्वा मदित्वा ततः, कृत्वा मदित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं, सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां, चिन्तामणिं धीमतां नित्यानन्दसुधां, नित्यानन्दसुधां निरन्तररमा, निरन्तररमां सौभाग्यमातन्वते, सौभाग्यमातन्वते। आम्नायाम्बुधि मादरेण सुमन सङ्घा समुद्यन्मनो मन्धानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते।